सरण त्र्यंबके गौरी नारायण नमोते गणेशापिकाभ्यां ओम मा नमते रुद्रमण्य बहुतो दैकवे नमः बाहुभ्यामुदते नमः नाते रुद्रशिवा तनोरघोरा पापकाशिनी दयानतनवा सन्तमया गिरिशन्तभिजागतिर्हिजामि पुङ्गिरिसन्तहते विभगतवे शिवाङ्गिरिततां कुरु मारि गोतेः पुरुकञ्जगत शिवे नवजधा त्वा गिरिसाक्षा वदामसि यथा नः ता प्रथमो दैव्यो भिगकामहिषतवाजम् भयम् तवाशजातु धात्यो धरातिः परासु परहापिदिव्यापयो गभीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदितः शान्तो मह्याम् मामिकाधिविवेशधामिदानिवायमहामयत्नानवर्पयामियोक्षाधिक्रावणो अदारिघञ्जिषोदजमाजिनः सुरभिनो मुखादर्शनपायो गुभितारि कथोभिदम् मिमिखे ृगभक्षिहव्यम् मा मधुपादारितायते मधुक्षरन्ति सिन्धवः मारेणः सन्तोषधेः मधुरतमुतो कसो मधुमत्पार्थिव गोरयः मधुद्यौ मधुमानो भरस्पतिर्मधुमाम् मधु सूर्यः माधुर्गावो भवन्तु नः अपाकुरसमृवयसूर्जे सन्तगुक्षमाहितम् मालपाकुरचयो रससंभो गृणामुतममुपयामभिहितो चिन्ताय स्वाजुष्टम् गृह्णामि कतेजो निरिन्द्राय स्वाजुष्टतमम् माधुतमालः तवसुद्धबालो परिमालसः श्रियाः शेतः शेताचो ऋणशेत